ताभ्यां तव किमनुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमभैरप्यतिकरां दशास्यो यद्बाहु न वितरणकण्डुपरवसान् शिरपद्माश्रेणी रचितचरणाम्बुरुहबले स्थिरायस्त्वद्भक्तिस्त्रिपुरहरभिस्फुर्जितमिदाम् अमुष्य त्वत्सेवा समधिगतसारं भुजवनां बलात् कैलासेऽपि त्वदति वसतौ विक्रमयत अलभ्या पाताले प्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासीत् ध्रुवमुपचितो मय्यति खल यदृद्धिं सूत्राम्रो वरद परमोचैरपि सति मधश्चक्रे बाण परिजनविधेयास्त्रिभुवना न।